वासुदेवाय। ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोग। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपोर्जवम् अहिंसा सत्यमक्रोधः त्यागशान्तिरपैशुनं दयाभूतेषललुप्तं मार्दवं हीरचापलं तेजक्षमधृतिशौचमद्रोहो नतिमानिता भवन्ति सम्पदं दैवीमभिजातस्य भारत। दम्भोदर्पाभिमानश्च क्रोधपारुष्यमेव च अज्ञानं च भिजातस्य पार्थसम्पदमासुरीं दैवीसम्पद्विमुख्याय निबद्धाय सुरीमता मासु च सम्पदं दैवीमभिजातसि पाण्डव। द्वौ सर्गलोकेऽस्मिन् दैवासुर एव च दैवविस्तरशः प्रोक्त आसुरं पार्थ मे शृणु। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न सचं नापि चाचारो न सत्यं तेषु विद्यते। असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहेतुकम्। एतं दृष्टिमवष्टभ्य नष्टात्मानल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहद्गृहीतसद्ग्राहन् प्रवर्तन्ते शुचिव्रताः। चिन्तामपरिमेयं च प्रलयान्तमुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः। आशापाशसतैर्बद्धा कामक्रोधपरायणाः इहन्ते कामभोगार्थ मन्यायेनार्थसञ्चयान्। इदमद्य मया लब्धमिमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम्। असौ मया हतः शत्रु हन्यस्य च परानपि ईश्वरोऽहमहं भोगी सिद्धेऽहं बलवान् सुखी। आढ्यभिजनवानस्मि कोऽन्यस्ति सदृशो मया जख्ये दास्यमिमुद्दिश्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च। आत्मसम्भाविताः स्तब्धा धनमानमदान्विताः जजन्ते नाम जागेस्ते दम्भेनाविधिपूर्वकम्। अहङ्कारं बलं दर्पं कामं क्रोधं च संस्थिताः मामात्मपरदेहेषु प्रद्विषन्तभसूयकाः। तानहं दुष्टः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभा नासुरीष्वेव जोनिषु। आसुरीं जोनिमापन्ना मूढजन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो जान्त्यधमं गतिं। त्रिविधं नरकसेदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभ तस्मादेतत्त्रयं त्यजेत्। एतैर्विमुक्ता कौन्तेय तमोद्धारे श्रीभिर्नरः आचरत्यात्मनः श्रेय ततो जाति परं गतिं। शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परं गतिं। तस्मात् शास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितौ ज्ञातशास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ओम तत्सदित् श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुरसम्पद्विभागयोग नाम षोडशोऽध्यायः। हरि ओम तत्सत्।